वीराः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु भद्रं गन्ने विश्वयामदेवाः भद्रं नश्रेवाक्षभिर्यजित्वाः स्थिरैरङ्गैः सृष्टवागमसस्तरोभिः क्षेमदेवैतञ्जदायुः ॐ हिरण्यवर्णाय पावकाय सुजातकस्य भूयास्विन्द्रः अग्निव्यागर्भं ददरे विरोपास्तारापश्यस्तो नाभवन्त जातागुं राजावरुणो जातिमध्ये सत्यानते नम पश्यश्च नानां वदश्चिदश्चिदयो या पावकास्तारापश्यस्तो नाभवन्त येन देवाः पवित्रेण आत्मानं पुनदे सदा तेन सकसकृतारेण पावमान्यः पुनन्दमान् राजापत्यं पवित्रम् ृणाभिपुणादमेदाजयप्यापुनादुस्तान्दर्भान् गृहीत्वा तान् करगोपरि विन्यस्य अर्घ्यजलं करकजलेन सिद्धं